ईपीजी पाठशालायै सर्वेभ्यः स्वागतम्। अहं राष्ट्रीयसंस्कृतसंस्थानस्य राजीव गांधी परिसरे व्याकरणविभागे आचार्यः अस्मि। मम नाम CSSN मूर्ति अस्ति। सम्प्रति परिभाषेन्दुशेखरे उपसंजनिष्यमाणनिमित्तोऽप्यपवादः उपसंजातनिमित्तमपि उत्सर्गं बाधते। अपवादो यद्यन्यत्र चरितार्थः तर्हि अंतरंगेण बाध्यते इति द्वे परिभाषे आश्रित्य अद्य पाठः प्रचलति। अत्र मुख्यांशाः एते सन्ति। प्रतिपदविधित्वविचारः, शेषाद्विभाषा इति सूत्रभाष्यविचारः, अयजे इन्द्रम् इत्यत्र अनुपपत्तिप्रदर्शनम्, आगमादेशयोः बाध्यबाधकभावः भवति न वा इति विचारः इत्येवमाद्याः विचाराः अत्र प्रस्तूयन्ते। तत्र गते पाठे तत्र उपसंजनिष्यमाणनिमित्तोऽप्यपवादः उपसंजातनिमित्तमप्युत्सर्गं बाधते इति परिभाषायाः अर्थं विचारः तत्र कृतः। यद्यपि इदानीम् उत्सर्गशास्त्रस्य प्रवृत्तिः अस्ति, अपवादशास्त्रस्य इदानीं प्रवृत्तिरेव नास्ति। तथापि अपवादशास्त्रस्य अवकाशः अत्र भविष्यति इति यदा चिन्तना भवति तदा उत्सर्गशास्त्रम् अत्र न प्रवर्तते इति विचारः तत्र कृतः। इदानीं विचारः कः इति चेत् अत्र प्रतिपदविधिः इति शास्त्रे कश्चित् विचारः अस्ति। पदं पदं प्रतिपदं, प्रतिपदं विधिः प्रतिपदविधिः इति। नाम तत् पदमुच्चार्य कार्यं यत्र विधीयते तच्छास्त्रं प्रतिपदशास्त्रं भवति इति। यथा अग्नेर्ढक्, अग्निशब्दमुच्चार्य ढक् प्रत्ययः विहितः। धर्मादनिच् केवलात् इति धर्मशब्दमुच्चार्य तत्र कार्यं विहितम्। एतादृशानि शास्त्राणि प्रतिपदविधि विधायकानि शास्त्राणि इति व्यवहारः। तत्र प्रतिपदविधिः कुत्र अन्तर्भवति इति इदानीं चर्चनीयः अंशः। परनित्य अन्तरंग अपवादशास्त्राणि अस्माकं सविधे सन्ति। इदानीं प्रतिपदविधि शास्त्रं कुत्र अन्तर्भवति? परे वा, नित्ये वा, अन्तरंगे वा, अपवादे वा इति चेत् अत्र अपवादे प्रतिपदविधेः अन्तर्भावः भवति इति सामान्यतः इदानीं वक्तुं शक्यते। अन्यथा यदि प्रतिपदविधिः पृथक् निर्देष्टव्यश्चेत् तदानीं परनित्य अन्तरंग अपवाद प्रतिपदविधयः अथवा परनित्य अन्तरंग अपवाद प्रतिपदविधीनाम् इत्येवं वा वक्तव्यं। तथा न दृश्यते। अतः कुत्रचित् अस्य अन्तर्भावः वक्तव्य एव। कुत्र अन्तर्भावः वक्तव्यः इति चेत् अपवादत्वं निरवकाशत्वेन
खलु। अतः अनवकाशत्वेन बाधकत्वे अपवादे एव प्रतिपदविधेः अन्तर्भावः वक्तुं शक्यते। अतः प्रतिपदविधेः बलीयस्त्वबोधकं वचनं पृथक् नावश्यकम् इति ग्रन्थकर्तुः आशयः। अत्र च प्रमाणं शेषाद्विभाषा इति सूत्रभाष्यमपि। शेषाद्विभाषा इति सूत्रं कप्रत्ययविधायकं सूत्रं। समासान्तः कप्रत्ययः। सूत्रार्थः एवमस्ति, अनुक्तसमासान्तात् शेषाधिकारस्थात् बहुव्रीहेः कप् स्यात् इति। सूत्रे शेषात् इति एकं पदमस्ति। अस्य पदस्य आवृत्तिं कृत्वा शेषः नाम उक्तादन्यः शेषः। अतः येभ्यः समासान्तप्रत्ययाः उक्ताः तद्भिन्नाः तदतिरिक्ताः ये सन्ति ते सर्वे अत्र अनुक्तसमासान्ताः भवन्ति तेभ्यः इत्यर्थः। एवमेव अन्यत् शेषपदमस्ति खलु, तस्य अयमर्थः शेषाधिकारपरः। एवञ्च अनुक्तसमासान्तात् शेषाधिकारस्थात् बहुव्रीहेः कप् स्यात् इत्यर्थः सिद्धान्तकौमुद्यां वर्णितः। उदाहरणमस्ति महायशस्कः, महायशाः इति। महत् यशः यस्य सः इति बहुव्रीहि समासे अलौकिकविग्रहवाक्यं सुपोधातु प्रातिपदिकयोः इच्छनेन लुकु एतत् सर्वं क्रियते चेत् महायशस् इति भवति। आत्मो भवति पूर्वपदे, महायशस् इति भवति। तस्मात् कोऽपि प्रत्ययः समासान्तः नोक्तः। अतः अत्र अनेन सूत्रेण कप्रत्ययः भवति। कप्रत्यये सति महायशस्कः इति रूपम्। यदा कप्रत्ययः न भवति तदानीं महायशाः इति रूपं भवति। अत्र अनुक्त इति कथनात् व्याघ्रपात् इत्यत्र कप्रत्ययः न भवति। तत्र पादस्य लोपो अहस्त्यादिभ्यः इत्यनेन समासान्तः विहितः। यद्यपि समासान्तः नाम समासस्य चरम अवयवः इति सामान्यतः व्यवह्रियते, परन्तु लोपोऽपि तत्र समासान्तः भवति इति भाष्यादिषु उक्तम्। अतः तत्र अनेन सूत्रेण विधीयमानः कप्रत्ययः न भवति, व्याघ्रपात् इत्येव भवति। एवमेव सुगन्धिः इत्यत्रापि गन्धस्य इतु उत्पूति सुसुरभिभ्यः इत्यनेन इकारः अन्तादेशत्वेन विहितः। अतः अयमपि उक्तसमासान्तः भवति। उक्तसमासान्तत्वात् अनुक्तसमासान्तत्व अभावात् अत्र कप्रत्ययः न भवति, सुगन्धिः इत्येव रूपं भवति। अत्र भाष्ये शेषग्रहणं किमर्थम् इति शङ्कां कृत्वा शेषग्रहणमनर्थकं ये प्रतिपदं विधीयन्ते ते बाधकाः भविष्यन्ति इति समाहितम्। अत्र भाष्यकारस्य अयम् आशयः भवति, यद्यपि पादस्य लोपो अहस्त्यादिभ्यः एवमेव गन्धस्य इदुत्पूति सुसरभिभ्यः इत्यादयः प्रतिपदविधयः भवन्ति, तथापि प्रतिपदविधित्वमात्रेण तस्य न बलवत्वं। निरवकाशत्वे सत्येव बाधकत्वे बीजम् इति। प्रतिपदविधित्वस्य स्वातन्त्र्येण बाधप्रयोजकत्वे
భాష్య అసంగతి స్పష్టైవ. అతః ప్రతిపద విధేః బలవత్వబోధకం వచనం న భాష్య సమ్మతం ఇది అనేన భాష్యేణ జ్ఞాయతే. క్వచిద్ అనవకాశత్వ అభావేపి పరనిత్యాది సమవధానే శీఘ్రోపస్థితికత్వేన పూర్వ ప్రవృత్తి ప్రయోజకం బలవత్వం ప్రతిపద విధేః వక్తుం శక్యం. ఏవం రీత్యా అర్థస్వీకారాదేవ స్వాంపి ఇది రూపసిద్ధిః భవతి. తత్ర సు నామ శోభనాః ఆపః యస్మిన్ తత్ స్వాపః. అన్యపదార్థః సరః. అత్ర న పూజనాత్ ఇది నిషేధాత్ ఋక్పూరబ్ధుః పథామానక్షే ఇది సమాసాంతః అప్రత్యయః న భవతి. అప్రత్యయః అ ఇది ప్రత్యయః అత్ర న భవతి. ద్వ్యంతరుపసర్గేభ్యో అపయీత్ ఇత్యనేన ఈకారోపి అత్ర న భవతి. తత్ర అపహ ఇతి కృతసమాసాంతః గృహీతవ్యः. ఏవంచ స్వప్ ఇతి శబ్దः భవతి నపుంసకే. తస్య ప్రథమా బహువచనే జస్ ప్రత్యయే స్వప్ జస్ ఇది స్థితే జస్యశోస్సిః ఇత్యనేన జసః స్థానే సి ఆదేశः. సి సర్వనామస్థానం ఇత్యనేన సర్వనామస్థాన సంజ్ఞా సి ఇత్యస్య వర్తతే. అతః స్వపు ఈ ఇది స్థితే అప్తృణ్ స్వశ్రునప్తృణేష్టృ క్షత్రుహోతృపోతృ ప్రశాస్త్రూణాం ఇత్యనేన ఉపధా దీర్ఘః. అబాదీనాం ఉపధాయాః దీర్ఘ స్యాత్ అసంబుద్ధౌ సర్వనామస్థానే పరే ఇత్యనేన ఉపధా దీర్ఘే దీర్ఘః. స్వాప్ ఈ ఇది జాతే నపుంసకస్య జలచః జలంతస్య అజంతస్య చ నుమాగమ స్యాత్ అసంబుద్ధౌ సర్వనామస్థానే పరే ఇత్యనేన జలంతలక్షణః నుమాగమః. అనుస్వారः పరసవర్ణः. ఏవంచ స్వాంపీ ఇది రూపం భవతి. అత్ర కౌముదీ గ్రంథోపి అస్మాకమస్తి ఏవం బోధయతి. నిత్యాత్ పరాదపి నుమః ప్రాక్ అప్తృణ్నితి దీర్ఘః ప్రతిపదోక్తత్వాత్ ఇది. యద్యపి నుమ్ నిత్యః పరః తథాపి నుమః ప్రాక్ అప్తృణ్నిచ్చనేన దీర్ఘః ప్రతిపదోక్తత్వాత్ భవతి ఇది కౌముదీకారస్య ఆశయः. తత్ర కారణం అప్తృణ్నితి దీర్ఘవిధాయక సూత్రే అప్శబ్దముచ్చార్య కార్యం విహితం. అతః దీర్ఘः అత్ర ప్రతిపదోక్తः భవతి. పరం దీర్ఘः న నిరవకాశः. ఆపః ఇత్యత్ర సావకాశः అస్తి. అతః సావకాశత్వేపి ప్రతిపద విధిః పూర్వం ప్రవర్తతే ఇది నిశ్చీయతే. నిరవకాశత్వేన న సావకాశత్వేపి ప్రతిపద విధిః పూర్వం ప్రవర్తతే ఇది నిశ్చీయతే. తత్రైవ సిద్ధాంతకౌముద్యాం నిరవకాశత్వం ప్రతిపదోక్తత్వం ఇతి పక్షే తు ప్రకృతే తద్విరహాత్ నుమేవ. ఇది నిరవకాశత్వం ప్రతిపదోక్తత్వం ఇత్యేవ సిద్ధాంతః ఇది యది చింత్యతే తదా ప్రకృతే నిరవకాశత్వరూప ప్రతిపదోక్తత్వం అత్ర దీర్ఘస్య నాస్తి. అతః అత్ర నుమేవ భవతి స్వంపి ఇత్యేవ రూపం భవతి ఇత్యపి సిద్ధాంతకౌముద్యాం
लिखितम् अस्ति। अत्र कैयटाशयः किञ्चित् परिशीलनीयः अस्ति। प्रत्ययोत्तरपदयोश्च इति सूत्रभाष्ये कैयटाचार्यः एवं वदति, परनित्यान्तरङ्गप्रतिपदविधयो विरोधिसन्निपाते तेषां मिथः प्रसंगे परबलीयस्त्वम् इति पंक्तिः वर्तते। तस्य अयमाशयः विरुद्धयोः द्वयोः शास्त्रयोः सन्निपाते एकस्मिन् लक्ष्ये प्रसक्तौ तेषां परनित्यादीनां मध्ये मिथः प्रसंगे परनित्ययोः युगपत् प्रसंगे उपात्तक्रमेण यत् परं तद्बलवद्भवति इति। अत्रापि प्रतिपदविधित्वेन निमित्तकत्वरूपम् अंतरंगत्वमेव तस्य बलवत्वे बीजम्। अंतरंगत्वेन रूपेण तस्य बलवत्वं वक्तव्यम्, न तु स्वातंत्र्येण प्रतिपदविधित्वं बाधकत्वप्रयोजकम्। स्वतंत्रेण प्रतिपदविधित्वं बाधकत्वप्रयोजकं न भवति इति। अतएव रमे इति रूपं सिद्ध्यति। तत्र रमा इत्यस्मात् प्रातिपदिकात् संबुद्धौ सुप्रत्ययः। सुप्रत्यये हे रमा सु इति स्थिते संबुद्धौ च आपएकारस्यात् संबुद्धौ इत्यर्थकेन रमा इति आकारस्य येत्वे हे रमे सु इति जाते इदानीं येङ्घ्रस्वात् संबुद्धेः इत्यनेन सुलोपे सति हे रमे इति रूपं भवति। अत्र हे रमासु इति स्थिते हल्याभ्यो दीर्घात् श्रुतिस्य प्रोक्तं हल इत्यनेन हलन्तात् परं दीर्घौ यो ज्ञापौ तदन्ताच्च परं सूतीसि इत्येतदप्रोक्तं हल्लुप्यते इति तस्य सूत्रस्य अर्थः। अतः प्रकृते आबन्तात् परत्वेन विद्यमान अपृक्तशोः लोपः प्राप्नोति। प्रतिपदोक्तत्वात् तु शीघ्रोपस्थितिगत्वेन संबुद्धौ च इत्यनेन येत्वं प्राप्नोति। इदानीं प्रतिपदोक्तत्वात् शीघ्रोपस्थितिगत्वेन येत्वं प्रवर्तते। येत्वप्रवृत्त्यनन्तरं हे रमेषु इति स्थिते इदानीम् एकारः आकारस्य स्थाने कृतः खलु, अतः स्थानिवद्भावेन आबन्तत्वम् आनयामः। आबन्तत्वे हल्यादिना इदानीं लोपः कर्तुं शक्यते खलु इति चेत् आबन्तत्वेपि स्थानिवद्भावेन आबन्तत्वेपि हल्यादिना अत्र लोपः न भवति। तत्र कारणं हल्याभ्यो दीर्घात् श्रुतिस्य प्रोक्तं हल् इति सूत्रे ञाप् इत्यत्र ङि इ आ आप् इति प्रश्लेषः शास्त्रसम्मतः अस्ति। इदानीं स्थानिवद्भावेन एकारेपि आबन्तत्वम् आनयामश्चेदपि आकाररूप आप् नास्ति। अतः अत्र हल्याभ्यो दीर्घास्य प्रोक्तं हल् इत्यनेन सुलोपः न भवति आब्रूपत्वाभावात् आकाररूपत्वाभावात् इत्युक्तम्। अतः अत्र एङ्घ्रस्वात् सम्बुद्धेः इत्यनेन सुलोपः भवति इति दीक्षितादिभिः समाहितम्। अन्यथा
यदि प्रतिपदविधेः बलवत्वम् अस्ति चेत् सामान्यरूपेणैव बलवत्वम् अस्ति चेत् पूर्वं सुलोपेपि प्रत्ययलक्षणेन येत्वे पूर्वं सुलोपः हल्याभ्यो दीर्घादेशस्य प्रक्तं हल् इत्यनेन सुलोपं कृत्वा तदनन्तरं प्रत्ययलक्षणेन इदानीं लोपः खलु अतः प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन सम्बुद्धिपरकत्वं स्वीकृत्य येत्वे रूपसिद्धौ एतादृशस्य प्रयासस्य आवश्यकता नास्ति खलु। अतः प्रतिपदोक्तविधिः न स्वतन्त्ररूपेण बलवान् न भवति इति भाष्यात् प्रतीयते। इदानीं परिभाषान्तरविचारः अत्र क्रियते। अयजे इन्द्रम् इति वाक्यसंस्कारपक्षे अनुपपत्तिः अस्ति। अत्र अयजे इति रूपं यजधातोः आत्मनेपदे लङ्लकारे उत्तमपुरुष एकवचने यज इ इति स्थिते इदानीम् अत्र लङ्लकारे लुङ् लङ् लुङ् ष्वडुदात्तः इत्यनेन अडागमे कर्तरि शपु इत्यनेन शपि अयज इ गुणे अयजे इन्द्रम्। इदानीं वाक्यसंस्कारपक्षे अत्र अयज इ इन्द्रम् इति स्थिते अयज इ इत्यत्र जकारोत्तरवर्ति अकारस्य इकारे परे गुणः प्राप्नोति। इ इन्द्रम् इत्यत्र अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घः प्राप्नोति। गुणसवर्णदीर्घयोः अत्र बाध्यबाधकभावः अस्ति। गुणः अचिपरे अवर्णात् अचिपरे गुणः, अतः गुणशास्त्रम् उत्सर्गशास्त्रमस्ति। अकः सवर्णे अचि सवर्णदीर्घः, अतः सवर्णदीर्घशास्त्रम् अपवादशास्त्रमस्ति। अतः इदानीं परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति पुनः उत्सर्गापेक्षया अपवादशास्त्रस्य प्राबल्यं शास्त्रकारेण निश्चितमस्ति। अतः अत्र गुणं बाधित्वा सवर्णदीर्घे सति अयजे इन्द्रम् इति रूपं न सिद्ध्यति। इत्यासेन मूलकारेण उक्तम् अयजे इन्द्रम् इत्यत्र अपवादेन सवर्णदीर्घेण बाधे रूपं न सिद्ध्यति इति आशंकां कृत्वा एषा परिभाषा आरब्धा। अपवादो यद्यन्यत्र चरितार्थस्तर्ह्यन्तरङ्गेण बाध्यते। अपवादः यदि अन्यत्र चरितार्थः तर्हि अन्तरङ्गेण बाध्यते। यदि अपवादशास्त्रस्य अन्यत्र चारितार्थ्यम् अस्ति चेत् प्रकृते अन्तरङ्गेणापि अपवादः बाध्यते। अन्तरङ्गस्यापि गुणस्य अत्र प्राप्तिः भवति। तथा चेत् अयजे इति गुणसहितं रूपं सिद्ध्यति इति। तर्हि इदानीं शङ्का उदेति, एतावत्पर्यन्तं भवद्भिः किमुक्तम्? अन्तरङ्गापेक्षया अपवादशास्त्रं प्रबलम् इत्युक्तम्। इदानीम् अपवादः यद्यन्यत्र चरितार्थः तर्हि अन्तरङ्गेण बाध्यते इति इदानीम् उच्यते। तर्हि इदानीम् अन्तरङ्गेण सर्वदा अपवादशास्त्रस्य बाधः भवति चेत् तर्हि इदानीम् अपवादशास्त्रम् एतत् अयञ्च अपवादः सर्वात्मना बलवान् भवति इति कथनं कथं संगच्छते यदि चेत् तस्य सर्व अपवादापेक्षया अन्तरङ्गस्य प्राबल्यं न वक्तव्यम्। एतादृशेषु स्थलेषु अपवादापेक्षया अन्तरङ्गस्य प्राबल्यं वक्तुं शक्यते इति। तत्र उच्यते
ఉత్సర్గాపవాద సంబంధి స్థాని నిమిత్తయోః ఏకత్వే ఉత్సర్గబాధనేన చరితార్థః అపవాదోపి తయోః భిన్నస్థాని నిమిత్త స్థలే అంతరంగేణ ఉత్సర్గేణ బాధ్యతే ఇది. ఇదానీం అయజ ఈ ఇంద్రం ఇత్యత్ర ద్వయోః కార్యయోః స్థాని నిమిత్తయోః ఏకత్వం అస్తి వా ఇది పరిశీలనీయం. అత్ర అయజ ఈ ఇంద్రం ఇది ఖలు. అయజ ఈ ఇత్యత్ర అకార ఇకారయోః గుణః, ఇకార ఇకారయోః సవర్ణదీర్ఘః. అతః భిన్న స్థానినౌ భిన్న నిమిత్తౌ. యత్ర ఇదానీం శ్రీశः దైత్యారిः ఇది స్వీకుర్మः. దైత్యారిः ఇది విషये దైత్య అరిः ఇత్యత్ర గుణः ప్రాప్నోతి సవర్ణదీర్ఘः ప్రాప్నోతి. గుణస్య సవర్ణదీర్ఘస్య చ స్థానినౌ నిమిత్తౌ చ సమానౌ. అతః ఏకస్థాని నిమిత్తకత్వే సమానస్థాని నిమిత్తకత్వే తత్ర ఉత్సర్గశాస్త్రం బాధిత్వా అపవాదశాస్త్రం సవర్ణదీర్ఘశాస్త్రం ప్రవర్తతే. తత్ర ఉత్సర్గబాధనేన అపవాదశాస్త్రం చరితార్థం. తాదృశः అపవాదः భిన్నస్థాని నిమిత్తస్థలే యది ఏతయోః ఉభయోః శాస్త్రయోః భిన్నస్థాని నిమిత్తస్థలే ప్రకృతే భిన్నస్థానినౌ భిన్న నిమిత్తౌ అతః అత్ర అంతరంగేణ ఉత్సర్గేణ అపవాదశాస్త్రస్య బాధః వక్తవ్యः. అతః ఏతాదృశేషు స్థలేషు ఏవ అంతరంగశాస్త్రస్య అపవాదశాస్త్రాపేక్షయా ప్రాబల్యం వక్తవ్యం. ఏవమేవ శ్రీశः ఇత్యత్రాపి శ్రీ ఈశः ఇత్యత్ర ఇకోయణ చి ఇత్యనేన యణాదేశः ప్రాప్నోతి. అకస్సవర్ణే దీర్ఘः ఇత్యనేన సవర్ణదీర్ఘः ప్రాప్నోతి. అత్ర సమానస్థాని నిమిత్తస్థలే ఉత్సర్గశాస్త్రస్య యణ్శాస్త్రస్య అపవాదశాస్త్రేణ సవర్ణదీర్ఘశాస్త్రేణ బాధః. అతః భిన్నస్థాని నిమిత్తస్థలే అంతరంగేణ ఉత్సర్గస్య బాధః అంతరంగేణ ఉత్సర్గేణ అపవాదశాస్త్రస్య బాధః కల్పయితుం శక్యతే ఇది. ఇతః పరం అన్యః విచారः అస్తి. ఆగమాదేశయోః బాధ్యబాధకభావः అస్తి వా ఇది. ఆగమాదేశయోః బాధ్యబాధకభావः న ఇది కయటాదయः వదంతి. తత్ర కారణం ఆగమः మధ్యే ప్రవిశతి. మిత్రవదాగమः శత్రువదాదేశः ఇది లోక వ్యవహారోపి వర్తతే. అతः ఆగమः మధ్యే ప్రవిశతి, ఆదేశः తస్య స్థానే ఆగచ్చతి. అతः ఉభయోः భిన్నఫలత్వాత్ బాధ్యబాధకభావः నాస్తి ఇది వదంతి. తత్ర కారణం తే ఇత్థం వదంతి. ఫలభేదः అస్తి ఉభయోः, అతः బాధ్యబాధకభావः न भवति इत्युक्त्वा तत्र लौकिकं दृष्टान्तमपि ते एवं प्रदर्शयन्ति. ब्राह्मणेभ्यः दधि दीयतां कंबलः कौण्डिन्याय इति
कश्चित् न्यायः वर्तते। अत्र कौण्डिन्यः ब्राह्मणः, अतः ब्राह्मणत्वेन तस्यापि दधि दीयते, कम्बलमपि दीयते, कम्बलदानमपि क्रियते। अत्र दधिदानस्य फलम् ओदनस्य संस्कारः, व्यञ्जनरूपेण तेन साकं भोक्तुं शक्यते। कम्बलदानस्य फलमस्ति शैत्यनिवारणम्। अतः भिन्नफलत्वात् दानेन वा कम्बलदानेन दधिदानस्य न बाधः। तद्वत् शास्त्रेपि फलभेदसत्वात् आगमादेशयोः बाध्यबाधकभावः न भवति इति। अतः आगमादेशयोः भिन्नफलत्वात् बाध्यबाधकभावः नास्ति इति छोस्सूडनुनासिके च इति सूत्रभाष्यव्याख्याने प्रदीपे कैयटः वदति। वस्तुतः ग्रन्थकारः वदति आगमादेशयोरपि बाध्यबाधकभावः अस्त्येव। केवलं ब्राह्मणेभ्यो दधीयतां कम्बलः कौण्डिन्याय इति लौकिकं न्यायं स्वीकृत्य आगमादेशयोः बाध्यबाधकभावः नास्ति कैयटाचार्यः वदति। भाष्यकाराणाम् आशयः कथमस्ति इति किञ्चित् वयं परिशीलयामश्चेत् भाष्यकारस्य सम्मतिः आगमादेशयोः बाध्यबाधकभावः अस्ति इत्यत्र वर्तते इति। दीर्घोकितः इति सूत्रे भाष्यकारेण उक्तम् अपवादो नुक् दीर्घत्वस्य यम्यम्यते इत्यादि स्थलेषु यमधातोः यङ् प्रत्यये इदानीं नुगतोनुनासिकान्तस्य इच्छनेन नुगागमः प्राप्नोति, दीर्घः प्राप्नोति। दीर्घोकितः अकितोऽभ्यासस्य दीर्घस्याद् यङ् यङ् लुकि च इच्छनेन दीर्घः प्राप्नोति। नुक् आगमः, दीर्घः आदेशः। अनयोः उभयोः अपि बाध्यबाधकभावम् उक्त्वा नुक् दीर्घत्वस्य अपवादः इत्युक्तम्। यदि भवदुक्तरीत्या भिन्नफलत्वात् ब्राह्मणेभ्यो दधीयतां कम्बलः कौण्डिन्याय इति न्यायमाश्रित्य यदि आगमादेशयोः बाध्यबाधकभावः न स्यात् तर्हि भाष्यकारः अपवादो नुग्दीर्घत्वस्य इति कथं वदति? अतः अनेन भाष्येण ज्ञायते आगमादेशयोः भिन्नफलत्वेपि बाध्यबाधकभावः भवत्येव इति भाष्यकाराणाम् आशयः वर्तते। भाष्यकारेण अविचारिताः विचाराः अस्माभिः न कर्तव्याः इति असकृत् नागेशभट्टः अस्माकं कृते स्मारयति तत्र तत्र। अतः आगमादेशयोः बाध्यबाधकभावः अस्त्येव इति निर्णीयते।